संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हमने कति, कदा इन प्रश्नवाचक शब्दों का अभ्यास किया है। आज हम वहां से आगे बढ़ेंगे। नमो नमः। नमो नमः। अद्य बुधवासरः। अद्य बुधवासरः। श्वः गुरुवासरः। श्वः गुरुवासरः। अद्य कः वासरः? अद्य बुधवासरः। पुनः वदतु। अद्य बुधवासरः। बुधवासरः कदा? भवती वदतु। बुधवासरः अद्य। अद्य समीचीनम्। श्वः कः वासरः? भवान् वदतु। श्वः गुरुवासरः। श्वः गुरुवासरः। श्वः गुरुवासरः। वदतु, पुनः वदतु। श्वः गुरुवासरः। गुरुवासरः कदा? श्वः गुरुवासरः। श्वः गुरुवासरः। परश्वः शुक्रवासरः। परश्वः शुक्रवासरः। शुक्रवासरः कदा? भवती वदतु। समीचीनम्। परश्वः कः वासरः? भवान् वदतु। परश्वः शुक्रवासरः। शुक्रवासरः कदा? भवान् वदतु। परश्वः शुक्रवासरः। समीचीनम्। अद्य बुधवासरः। ह्यः मंगलवासरः। ह्यः मंगलवासरः। मंगलवासरः कदा? ह्यः मंगलवासरः। वदतु, पुनः वदतु। ह्यः मंगलवासरः। ह्यः मंगलवासरः। ह्यः मंगलवासरः। परह्यः सोमवासरः। परह्यः सोमवासरः। भवान् वदतु। परह्यः कः वासरः? परह्यः सोमवासरः। समीचीनम्। सोमवासरः कदा? भवती वदतु। सोमवासरः परह्यः। समीचीनम्। इदानीम् एवमेव अभ्यासं कुर्मः। अद्य भानुवासरः इति चिन्तयन्तु। अद्य भानुवासरः इति चिन्तयन्तु। अहं प्रश्नं पृच्छामि, वदन्तु। अद्य भानुवासरः। भवती वदतु। भानुवासरः कदा? अद्य भानुवासरः। अद्य भानु। सोमवासरः कदा? भवती वदतु। श्वः सोमवासरः। समीचीनम्। मंगलवासरः कदा? भवान् वदतु। परश्वः मंगलवासरः। समीचीनम्। अद्य कः वासरः? अद्य भानुवासरः। शनिवासरः कदा? प्रकाशः वदतु। शनिवासरः कदा? ह्यः शनिवासरः। शुक्रवासरः कदा? भवती वदतु। परह्यः शुक्रवासरः। समीचीनम्। इदानीं भवन्तः वदन्तु। अद्य वदन्तु। अद्य परश्वः। मास्तु, केवलम् अद्य, श्वः, परश्वः एवम् अभ्यासं कुर्वन्तु। अद्य बुधवासरः। अद्य बुधवासरः। श्वः गुरुवासरः। गुरुवासरः कदा? श्वः गुरुवासरः। शुक्रवासरः कदा? परश्वः शुक्रवासरः। उत्तमम्। परश्वः शुक्रवासरः। प्रपरश्वः शनिवासरः। प्रपरश्वः शनिवासरः। शनिवासरः कदा? पुनः वदन्तु। उत्तमम्। ह्यः मंगलवासरः। ह्यः मंगलवासरः। मंगलवासरः कदा? सोमवासरः कदा? समीचीनम्। परह्यः सोमवासरः। प्रपरह्यः भानुवासरः। प्रपरह्यः भानुवासरः। भानुवासरः कदा? पुनः वदन्तु। समीचीनम्। इदानीं पुनः एकम् अभ्यासं कुर्मः। ह्यः शुक्रवासरः इति चिन्तयन्तु। ह्यः शुक्रवासरः इति चिन्तयन्तु। अहं प्रश्नं पृच्छामि, उत्तरं वदन्तु। शनिवासरः कदा?
ह्यः शुक्रवासरः शनिवासरः कदा अद्य शनिवासरः समीचीनं शनिवासरः कदा अद्य शनिवासरः भानुवासरः कदा उत्तमं सोमवासरः कदा परश्वः सोमवासरः मंगलवासरः कदा मंगलवासरः उत्तमं पुनः चिन्तयन्तु ह्यः शुक्रवासरः गुरुवासरः कदा परह्यः गुरुवासरः बुधवासरः कदा परह्यः बुधवासरः मंगलवासरः कदा प्रपरह्यः प्रपरह्यः वदतु पुनः वदन्तु मंगलवासरः पुनः वदन्तु अद्य श्वः परश्वः प्रपरश्वः अद्य ह्यः परह्यः प्रपरह्यः। इन शब्दों का अर्थ आप समझ गए होंगे। इनके साथ आपने दिनों के नाम भी सीखे, जैसे भानुवासरः सोमवासरः मंगलवासरः बुधवासरः गुरुवासरः शुक्रवासरः शनिवासरः। इदानीं कः समयः पंचवादनम् समीचीनं कः समयः षड्वादनम् इदानीं कः समयः द्वादशवादनम्। घड़ी देखकर समय कैसे बताना है यह भी आपने सीखा। इसका अब हम और भी अभ्यास करेंगे। कः समयः वदतु एकवादनम् उत्तमं कः समयः द्विवादनम् उत्तमं कः समयः त्रिवादनम् साधु समीचीनम् इदानीं कः समयः चतुर्वादनम् समीचीनम् इदानीं कः समयः वदतु सपाद पंचवादनम् सपाद पञ्चवादनम् पंचवादनम् इदानीं पादोन षड्वादनम् इदानीं कः समयः वदतु पञ्च अधिक षड्वादनम् पञ्च अधिक षड्वादनम् पुनः वदन्तु पंच अधिक षड्वादनम् समीचीनम् इदानीं कथयन्तु दश अधिक षड्वादनम् समीचीनम् इदानीं वदन्तु विंशति अधिक षड्वादनम् पुनः वदन्तु विंशति अधिक षड्वादनम् विंशति अधिक षड्वादनम् इदानीं वदन्तु पंचविंशति अधिक षड्वादनम् पञ्चविंशति अधिक षड्वादनम् वदन्तु पंचविंशति अधिक षड्वादनम् इदानीं पंच न्यून सप्तवादनम् पञ्च ऊन सप्तवादनम् इदानीं कः समयः दश न्यून सप्तवादनम् इदानीं कः समयः पादोन सप्तवादनम् समीचीनम् उत्तमम् वयं प्रातःकाले मिलामः चेत् किं वदामः सुप्रभातम् किं वदामः सुप्रभातम् पुनः वदन्तु सुप्रभातम् रात्रौ किं वदामः शुभरात्रिः किं वदामः शुभरात्रिः पुनः वदन्तु शुभरात्रिः अन्यसमये मिलन्ति चेत् किं वदामः नमो नमः वदन्तु नमो नमः अथवा नमस्कारः वदन्तु नमस्कारः अथवा नमस्ते नमस्ते समीचीनं प्रातः किं वदन्ति सुप्रभातम् सायङ्काले रात्रौ किं वदन्ति शुभरात्रिः अन्यस्मिन् समये किं वदन्ति नमो नमः नमस्ते क्षम्यतां कक्षणम्
हरि ओम् आम् अहं वेङ्कटरमणः कुशलं कुशलम् अस्तु सायङ्काले आगच्छामि पञ्चवादने आगच्छामि अस्तु धन्यवादः धन्यवादः अस्तु पश्यन्तु यदा दूरवाणी आगच्छति तदा किं वदन्ति हलो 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 स्थाने हरि ओम् इति वदामः किं वदामः हरि ओम् पुनः वदन्तु हरि ओम् एवं कृत्वा वदन्तु हरि ओम् समीचीनम् सुप्रभातम, शुभरात्रि, नमो नमः इत्यादि शिष्टाचार संबंधी वाक्य है। हेलो के स्थान पर हम अगर हरिओम का प्रयोग करें तो अत्यंत सुंदर लगेगा। पश्यन्तु अत्र दण्डः अस्ति, चमसः अस्ति, दन्तकूर्चः अस्ति, दूरवाणी अस्ति, करवस्त्रम् अस्ति, पुस्तकम् अस्ति। पश्यतु दण्डः अहं दण्डं स्वीकरोमि, चमसः अहं चमसं स्वीकरोमि, दन्तकूर्चं स्वीकरोमि, सिक्थवर्तिका सिक्थवर्तिकां स्वीकरोमि, अंकनी अंकनीं स्वीकरोमि, लेखनी अहं लेखनीं स्वीकरोमि, दूरवाणी अहं दूरवाणीं स्वीकरोमि, करवस्त्रं स्वीकरोमि, पुस्तकं स्वीकरोमि। इदानीम् अहं पुस्तकं स्थापयामि, करवस्त्रं स्थापयामि, दूरवाणीं स्थापयामि, लेखनीं स्थापयामि, अंकनीं स्थापयामि, दण्डं स्थापयामि, दन्तकूर्चं स्थापयामि, चमसं स्थापयामि, अहं पुस्तकं ददामि, दण्डं ददामि, दण्डं ददामि, दूरवाणीं न ददामि, दूरवाणीं न ददामि, सिक्थवर्तिकां ददामि, दन्तकूर्चं ददामि, लेखनीं ददामि, अहं चमसं ददामि, स्वीकरोतु, अंकनीं ददामि, अंकनीं ददामि। भवान् किं ददाति? पुस्तकं ददामि। भवती किं ददाति? भवान् किं ददाति? भवती किं ददाति? अहं दन्तकूर्चं ददामि। उत्तमम्। भवान् किं ददाति? अहं दण्डं ददामि। समीचीनं। किं ददाति भवती? अहं सिक्थवर्तिकां ददामि। समीचीनं। भवती किं ददाति? अहं लेखनीं ददामि। अस्तु समीचीनं, धन्यवादः। भवतः नाम किम्? मम नाम सुशीलेन्द्रः। अहं सुशीलेन्द्रं पृच्छामि, सुशीलेन्द्रं। भवत्याः नाम किम्? मम नाम सिन्धु। अहं सिन्धुं पृच्छामि। भवत्याः नाम किम्? मम नाम वेदवती। अहं वेदवतीं पृच्छामि। सुशीलेन्द्रः सुशीलेन्द्रं, सिन्धुः सिन्धुं, वेदवती वेदवती। उत्तमम्। इदानीम् अहम् एतत् दर्शयामि, अभ्यासं कुर्मः। राधे श्यामः, राधे श्यामं, बाबुलालं, रामानन्दं, शिक्षकम्, आपणिकं, वित्तकोशं, नायकं, विद्यालयं, मन्दिरं,
उत्तमं समीचीनं भगवद्गीता परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे अहं भगवद्गीतां पठामि अहं भगवद्गीतां पठामि भवन्तः किं किं पठन्ति वदन्तु अहं वार्तापत्रिकां पठामि उत्तमम् अहं रामायणं पठामि समीचीनम् अहं काव्यं पठामि उत्तमम् अहं महाभारतं पठामि उत्तमम् अहं वेदान्तं पठामि समीचीनम् अहं सुन्दरकाण्डं पठामि उत्तमम् अहं सुभाषितं पठामि अहं विद्यालयं गच्छामि विद्यालयः विद्यालयम् अहं विद्यालयं गच्छामि भवन्तः कुत्र कुत्र गच्छन्ति वदन्तु अहं मुम्बै नगरं गच्छामि समीचीनम् अहं बिहारं गच्छामि उत्तमम् अहं तिरुपतिं गच्छामि समीचीनम् अहम् अरण्यं गच्छामि अरण्यं गच्छति हा अहं मन्दिरं गच्छामि समीचीनम् अहं स्वर्गं गच्छामि समीचीनम् उत्तमम् इदानीं वयम् एकम् अभ्यासं कुर्मः माधवः ग्रामः गच्छति माधवः ग्रामं गच्छति माधवः ग्रामं गच्छति वाक्यं वदन्तु माधवः ग्रामं गच्छति माधवः विद्यालयं गच्छति माधवः मथुरां गच्छति माधवः वाटिकां गच्छति माधवः दिल्लीं गच्छति माधवः पुरीं गच्छति समीचीनम् इदानीं भवन्तः वाक्यं वदन्तु कः कः कुत्र गच्छति इति ज्ञातं वा भवती वदतु पवित्रा चलनचित्रमन्दिरं गच्छति समीचीनं दीपिका इन्द्रलोकं गच्छति समीचीनं शिलेन्द्रः पातालं गच्छति हरीशः हिमालयं गच्छति उत्तमम् अनन्तः अरण्यं गच्छति एवम् इदानीं पुनः अभ्यासं कुर्मः बालकः आपणः गच्छति पश्यन्तु बालकः आपणं गच्छति वदन्तु बालकः आपणं गच्छति गणेशः विदेशं गच्छति माता नगरं गच्छति सुधा वनं गच्छति यानं वाटिकां गच्छति शीला आग्रां गच्छति प्रदीपः नदीं गच्छति समीचीनं दंडम दंतकूर्चम पुस्तकम दूरवाणीम लेखनीम ये सब द्वितीय विभक्ति के रूप है। अकारांत आकारांत तथा ईकारांत शब्दों के द्वितीय विभक्ति एक वचन के रूप में अम ध्वनि हमारे कानों में बजती है। इदानीं वयम् एकं सुभाषितं शृणुमः अन्नदानं परं दानं विद्यादानमतः परम् अन्नेन क्षणिका तृप्तिः यावज्जीवं च विद्यया अन्नदानं परं दानं विद्यादानमतः परम् अन्नेन क्षणिका तृप्तिः यावज्जीवं च विद्यया दानं करणीयम् अन्नदानं यदि कुर्मः
महादानम् इति वदन्ति, अन्नदानं महादानं। परन्तु अन्नेन क्षणिका तृप्तिः। यदि अन्नदानं कुर्मः, यदा बुभुक्षा भवति तावत्पर्यन्तं तिष्ठति, एकं दिनं वा अर्धदिनं वा तिष्ठति। परन्तु यदि विद्यादानं कुर्मः यावज्जीवं तिष्ठति। अतः विद्यादानं महादानम् इति सुभाषितकारः वदति। दानों में अन्नदान तो उत्तम है ही, परंतु विद्यादान सर्वोत्तम दान है, क्योंकि अन्नदान कुछ ही समय के लिए आपकी भूख मिटाएगा, आपको तृप्त करेगा, परंतु विद्यादान आपके जीवन भर की तृष्णा को तृप्ति प्रदान करेगा। अहम् एकां कथां कथयामि, शृण्वन्तु। चन्द्रगुप्तः इति एकः महाराजः आसीत्। सः महाराजः मगधदेशं पालयति स्म। मगधदेशस्य राजा आसीत्। तस्य अमात्यः, चन्द्रगुप्तस्य अमात्यः चाणक्यः इति। सः बहु बुद्धिमान्, निस्पृहः च आसीत्। आशा नास्ति तस्य। यद्यपि सः महाराजस्य अमात्यः, तथापि सः सरलजीवनं यापयति स्म, सामान्यजीवनं, सरलजीवनं यापयति स्म। एकदा चन्द्रगुप्तः चाणक्यम् आह्वयति, प्रजाभ्यः दातुं कम्बलान् यच्छति, प्रजाभ्यः वितरणं करोतु इति। सः चाणक्यः तस्य गृहं नयति, कम्बलान् तस्य गृहं नयति। वस्तुतः चाणक्यः महा अमात्यः, तथापि सः सामान्यकुटीरे वासं करोति। सः कम्बलान् तस्य कुटीरं नयति। चाणक्यः गृहं नीत्वा अत्र राशिं कृतवान्। कम्बलानां राशिः अस्ति अत्र। शैत्यकालः आसीत्। सः शयनं कृतवान्। बहु शैत्यं, सः कम्पते स्म। तथापि सः कम्बलं विना शयनं कृतवान्। एकः चोरः, एषः महाधनिकः अस्ति, यथा महाराजस्य अमात्यः, अस्य गृहे बहूनि धनानि सन्ति, चोरयामः इति मित्रेण सह आगतवान्। आगत्य पश्यति, चाणक्यः निद्रां करोति। शैत्यकालः, बहु शैत्यमस्ति, कम्पते। तथापि सः पार्श्वे पश्यति, कम्बलानां राशिः अस्ति, तथापि सः न धृतवान्। एतयोः बहु आश्चर्यम् अभवत्। कम्बलानां राशिः अस्ति, चाणक्यः तथैव सुप्तवान्, पत्नी अपि तथैव सुप्तवती इति तस्य आश्चर्यम् अभवत् चोरस्य। अनन्तरं सः चोरः अन्तः गत्वा चाणक्यम् उत्थापयति। चाणक्यः उत्थाय उपविशति। भोः, किमर्थम् आगतवन्तः इति पृच्छति। अनन्तरं चोरः पृच्छति, भोः महाशय, अत्र कम्बलानां राशिः अस्ति, तथापि न धृतवान् किल? शैत्यकालः, शैत्यम् अस्ति, किमर्थम् एवं कृतवान्? किमर्थं न धृतवान् इति सः चोरः कुतूहलेन पृच्छति। तदा चाणक्यः एवं वदति, भोः, कम्बलानां राशिः अस्ति, राजा मदर्थं न दत्तवान्, कम्बलान् मदर्थं न दत्तवान्, प्रजाभ्यः वितरणं कर्तुं दत्तवान्। अतः अहम् एतान् कम्बलान् न धरामि इति सः वदति। चोरस्य आश्चर्यं भवति, किमर्थम् एवमस्ति इति। तदा चोरः वदति, तदा चोरः चाणक्यं पृच्छति, महाशय, भवान् कीदृशः दयालुः अथवा निस्पृहः अस्ति? वयम् इतः परं चौर्यकार्यं न कुर्मः। अतः भवतः सकाशात् वयं शिक्षितवन्तः। अतः इतः परं वयं चौर्यकार्यं न कुर्मः इति ते
चौर्यकार्यं त्यक्त्वा सज्जनाः भवन्ति। तदा चोरः वदति, भोः भवतः निस्पृहतां दृष्ट्वा अस्माकं लज्जा भवति, वयम् इतः परं चौर्यकार्यं न कुर्मः इति क्षमां याचन्ति। कथायाः अर्थः ज्ञातः वा? अहो चाणक्यस्य निस्पृहता। अस्तु, धन्यवादः। नमो नमः। नमो नमः।